सर्वकार्येषु सर्वदा। जय तो भारतम जय तो संस्कृतम एपी संस्कृत स्टडीज यूट्यूब चैनल को समस्त को स्वागतम। श्रद्धेय छात्र छात्री मैंने आज आम मैंने युक्त दुई एमएल संस्कृत पद्य भागस्थ दुईटी विषय जहाँ आगामी बोर्ड एग्जामिनेशन रही विषय हूँ राम अमर रघुवंशम प्रथम सर्ग श्लोक नंबर 1 रु 30 एवं दशावतार स्तुति यही दुईटू आम किसी सिलेक्टिव क्वेश्चंस शॉर्ट क्वेश्चन आंसर डिस्कशन करिवा। प्रथमे आमर विषय रघुवंशम को आम नेवा। प्रथम प्रश्न कालिदास किंभूतो पार्वती परमेश्वर वंदते। कवि काव्यारंभे मंगलाचरणं कर्तुं कामः पार्वती परमेश्वरयोः वंदनं करोति। जगतः पितरौ पार्वती परमेश्वरौ एकत्र विराजमानौ स्तः तथैव प्रत्येक शब्दस्य अर्थ एकत्र रूपेण विद्यते। अत्र अतः कविना उक्तं यत् जगज्जननी परमेश्वर शिवः लोकस्य पिता, जगज्जननी पार्वती अस्य लोकस्य माता। तौ पार्वती परमेश्वरौ शब्दार्थौ इव नित्य संबंधौ भवतः नित्य सम्मिश्रितौ भवतः। अतः काव्य निर्माण प्रसंगे शब्दार्थयोः सम्यक अवबोधनार्थं ज्ञानार्थं कविः तौ वंदते। परवर्ती प्रश्न कवि कालिदास आत्मानं कथं वामनेन सह तुलयति। यदा वामनः खर्गोपि लोभात् उन्नत पुरुषेण लभ्यं पदं प्राप्तं व फलं प्राप्तं बाहुं प्रसार्य उपहास्यतां प्राप्तं भवति, तथैव कविना प्राप्यं काव्य निर्माण जनितं कीर्तिं लब्धुं मूढ़ोपि कालिदासः उपहास्यतां गमिष्यति इति आशंक्य आत्मानं वामनेन सह तुलयति स्म। परवर्ती इंपोर्टेंट प्रश्न कथम दिलीप प्रजापालनम अकरोत्। यथा कुशल सारथिना प्रेरिताः रथनेमयः अभ्यस्तमार्गत विच्युताः न भवन्ति, तथैव दिलीपस्य प्रजाः तस्य नियन्त्रणात् मनुकृतमार्गात् ईषदपि विचलिताः न बभूवुः। रवेः सहस्रगुणं वर्षितुं रवेः सहस्रगुणं वर्षितुं जलग्रहणात् सह प्रजानं भूत्यर्थं ताभ्यः षष्ठंश रूपं करम् अग्रहीत्। परवर्ती इंपोर्टेंट प्रश्न कथम दिलीप प्रजानं पिता आसीत्। राजा दिलीपः प्रजानं विनयधानात् सन्मार्ग प्रवर्तनात् वा भयहेतुभ्यः रक्षणात् आपद निवारणात् वा तथा भरणात् अन्न पानादिभिः पोषणात् वास्तवतः तेषां पिता अभूत्। तासां पितरः केवलं जन्ममात्रकर्तारः भूत्वा तेषां गृहे अतिष्ठन्।
परवर्ती प्रश्न अर्थकामो कथम दिलीपस्य धर्म इव आस्ताम्। महामनीषी राजा दिलीपः लोकप्रतिष्ठार्थं दण्डजुग्यन् जनान् वा दण्डितवान्। सन्तानाय गृहस्थाश्रमम् आचरितवान् वा परिणीतवान्। अनेन प्रकारेण अर्थकामो तस्य धर्म एव गतो। परवर्ती प्रश्न दिलीपस्य सर्वे गुणाः कथं परार्थैकफलाः अभूवन्। दिलीपस्य कृते रोगिणः औषधम् इव शिष्टजनः शत्रुरपि प्रियः दुर्जन सदृशो सर्पदष्टा अंगुली इव त्याज्यः च आसीत्। स्रष्टा तं दिलीपं महाभूत समाधिना संसर्ज इति कविनात्र उक्तम्। अतः तस्य सर्वे गुणाः यतः तस्य सर्वे गुणाः परार्थैकफलाः आसीत् इति अनेन प्रकारेण कविना उक्तम्। अत्र परवर्ती प्रश्न दिलीपस्य स्वरूपगुणान् चरित्रं वा वर्णयत। वैवस्वत मनोः वंशे राजा दिलीपस्य वक्षस्थलं विशालं वृषस्कन्ध इव स्कन्धौ च आसन्। सः शालप्रांशु इव महाभुज आसीत्। स्वव्यापारानुरूपदेहधारी मूर्तिमान् क्षत्रपराक्रमः इव आसीत्। तस्य तेजः सर्वप्राणिनः अभिभवति स्म। उन्नतशरीरेण असौ राजा दिलीप मेरुपर्वत इव पृथ्वीम् आक्रम्य स्थितः। परवर्ती प्रश्न दिलीपस्य अर्थसाधनद्वयं किं तत् उपस्थापयत। दिलीपः प्रजावस्थल राजा आसीत्। चतुरङ्गबलं तस्य छत्रचामरादि तुल्यम् उपकरणं बभूव। शास्त्रेषु अव्याहता बुद्धि धनुषि स्वस्य धनुषि आरोपिता ज्या तस्य अर्थसाधनद्वयम् आसीत्। दिलीपः कीदृशीं पृथिवीम् एकपुरीमिव सशास। दिलीपः तादृशीं पृथिवीम् एकपुरीमिव शासितवान्। जं परितः समुद्रकूलानि प्राचीरभूतानि आसन्। स्वयं समुद्राः जस्याः दुर्गवेष्टना सदृशाः जाताः। यत्र अन्यस्य कस्यापि नरपतेः शासनं नासीत्। इथला रघुवंशर षट क्वेश्चन आंसर्स। तापरे आमे जेवा दशावतार स्तुतिर जहाँ द्वितीय पद्यभागस्थ विषय भगवतः मत्स्यावतारं जयदेवेन कथम उपस्थापितं वा विरचितं तत् वर्णयत। कल्पान्ते जोगनिद्रारूढस्य प्रजापतेः मुखत निःसृतान् वेदान् दितिसुतः हयग्रीवः यदा अपहृतवान् तदा प्रलयकाले अपहृतान् देवान् जलमग्नान् दृष्ट्वा
भगवान विना खेदम नौकाचरित्रम आधाय मत्स्य रूपेण असुरम निहत्य वेदन तत्कवलत रक्षितवान। परवर्ती प्रश्न, गीत गोविंदकारः केन प्रकारेण कच्छप चरित्रं वर्णितवान् तदुपस्थापयत। पुरा समुद्र मंथन काले मंदर पर्वतं स्थिरीकर्तुं देवदानवानां प्रार्थनां श्रुत्वा भगवान् कच्छपावतारं वा कूर्मावतारं धृतवान्। पर्वत संचालनेन कूर्मपृष्ठे व्रणसमुदायः उत्पन्नः एवं भूते विशाले कूर्मरूपस्य पृष्ठे जे गौरवयुक्ताः ख्याताः सम्भूताः तदेव पृष्ठे पृथ्वी स्थिरा भूत्वा अभवत्। अनेन प्रकारेण भगवता कच्छपावतारं वा कूर्मावतारं वर्णितम्, कवि जयदेवेन वर्णितम्। परवर्ती प्रश्न, भगवतः बलरामावतारं हलधर रूपं वा वर्णयत। एकदा बलराम कादम्बरीपान प्रमत्तः सन् जलक्रीडार्थं जमुनाम् आहूतवान्। जमुना तद्वचनं मत्तप्रलापस्य वचनमिति मत्वा गर्वेण तदन्तिके नागता। तस्याः गर्वहरणाय हलधरस्य हलाघातभयेन आगतायाः जमुनायाः दीप्तिसदृशं नीलमेघ समं वसनं बलरामः अति शुभ्रे तस्य अतिशुभ्रे शरीरे धृतवान्। परवर्ती प्रश्न, रामरूपेण भगवान् किम् अकरोत्। भगवान् हरिः रामरूपम् आधाय दशमुखस्य रावणस्य शिरच्छेदं कृतवान्। 10 दिशासु तस्य मस्तकम् उपहाररूपेण इन्द्रादिभ्यः 10 दिक्पालेभ्यः वितरितवान्। अनेन दशमुखवधेन दिक्पालानाम् आशा पूर्णा बभूव तथा धर्मस्य स्थापनं जातम्। किमर्थं भगवान् वामनरूपं धृतवान्। देवानां पराजयत् भृशं दुःखिता देवमाता अदितिः जगत्पीडा दायकस्य बलेः असुरराजस्य बलेः वधाय विष्णुं शरणं गता। स्वयं भगवान् वामनरूपेण तस्याः अदितेः गर्भात् जाता। छलेन सह बलिं त्रिपाद विक्षेपेण अधोलोकं प्रेषयित्वा जगत् उद्धृतवान्। हरेः बुद्ध शरीरं वा बुद्ध रूपं केन प्रकारेण जयदेवेन वर्णितं। भगवान् केशवः बुद्ध शरीरं धृत्वा पशुघात परं यज्ञ विधायकं वेदवाक्य समूहं निंदितवान्। अहिंसा परम धर्म इति नीतिं प्रसार्य च दयार्द्रचितः प्राणी विनाशकं यज्ञ करणम् अनुचितमिति बुद्ध शरीरेण प्रतिपादितम्। शेष प्रश्न, भगवान् कृष्णः
कथम कल्कि शरीरम अधारयत अथवा भगवतः कल्क्यवतारं वर्णयत। भगवान केशवः अस्मिन् कलियुगान्ते पाप निरतानां म्लेच्छानां समूहस्य निहननाय वा विनाशाय हरेः अतिभयंकरं धूमकेतुमिव खड्गं धारयति। कलियुगान्ते अनेन खड्गेन शास्त्राचारहीनानां म्लेच्छानां विनाशः स्यात्। अनन्तरं कृतयुगस्य प्रतिष्ठा भविष्यति। ये थिला आमर आजिर पद्यभागस्थ आलोचना जहाँकि परीक्षा पई उपादेय मन करी करागला। यही आलोचना तुम मानंको भल लगी तुम मानक परीक्षा पई उपयोगी मन करी तुम माने